इदं मैत्री संस्कृत संस्कृति प्रतिष्ठानं सम्प्रति वार्ताः श्रूयन्तां प्रवाचिका पूर्णिमा मुत्नाळ। राज्यसभायां 20 राज्यानां 59 सदस्यानां सौप्रस्थानिक समारोहः अस्ति। अत्रावसरे प्रधानमन्त्री नरेन्द्र मोदी न्यगादीत् यत् संसदीय लोकतन्त्रे एतेषां योगदानं सदैव स्मरणीयं भविष्यति। सहैव राजनीतिक्षेत्रे कदापि पूर्णविरामः न भवति, यतः एतेषाम् अनुभवः राष्ट्राय सदैव प्रासंगिको वर्तते। प्रधानमन्त्रिणा अवलोकितं यत् सौप्रस्थानिक समारोहे सर्वे सदस्याः दलीय राजनीतितः पृथक् भूत्वा एकां समानां भावनां प्रदर्शयन्ति। निवर्तमानम् उपसभापतिं हरिवंश महोदयम् उद्दिश्य मोदी महोदयः अवदत् यत् तेन दीर्घकालं यावत् सदनस्य उत्तरदायित्वं कुशलतापूर्वकं निर्यूढम्। इतः प्राक् सदनस्य सभापतिः सीपी राधाकृष्णन् महोदयः अवदत् यत् प्रतिवर्षद्वये तृतीयांश सदस्यानां निवृत्तिः राज्यसभायाः घटनात्मक स्थैर्यं रक्षति, येन नूतन सदस्यानां कृते मार्गः प्रशस्तः भविष्यति। विपक्षस्य नेता मल्लिकार्जुन खर्गे महोदयः स्ववक्तव्ये अवदत् यत् ये राजनीतिक्षेत्रे सार्वजनिक जीवने च सन्ति ते देशसेवया कदापि श्रान्ताः भवन्ति न च निवृत्ताः। लोकसभया ह्यः एकं राष्ट्रम् एकं निर्वाचनम् इत्याख्ये विधेयके परीक्षणरतायाः संयुक्त सदन संसदीय समित्याः कार्यकलापं 2020 सत्रस्य अन्तिम सप्ताहस्य प्रथमदिवसं यावत् विस्तारितम्। अस्य विधेयकस्य मुख्य लक्ष्यं लोकसभा राज्यसभा विधानसभानां च निर्वाचनं युगपदेव सम्पद्येत इति अस्ति। सर्वकारेण विमान संस्थाः आदिष्टाः यत् यात्रिभ्यः उचित सौलभ्य प्रदानाय विमानस्य आसनचयने न्यूनतमं 60% आसनानि निःशुल्कं प्रापयेयुः इति। नागरिक उड्डयन मन्त्रालयेन ह्यः नागरिक उड्डयन महानिर्देशालयस्य माध्यमेन यात्रिणां सौलभ्यं पारदर्शितां तथा च सर्वासु विमानसंस्थासु समान कार्यप्रणालीं सुदृढीकर्तुं नूतनाः निर्देशाः निस्सारिताः। मन्त्रालयेन निर्दिष्टं यत् एकेनैव PNR इति क्रमेण यात्रां कुर्वन्तः यात्रिणः एकत्रैव उपावेशनीयाः, यथा सम्भवं च तेभ्यः समीपस्थ आसनानि प्रदातव्यानि। रेल मंत्री अश्विनी वैष्णवः अवोचत् यत् वन्दे भारतं रेलयानानि यात्रिकाणां सुरक्षां वर्धयितुं बहुभिः उन्नत सुरक्षा वैशिष्ट्यैः युक्तानि सन्ति। ह्यः लोकसभायां प्रश्नकालसमये अनुपूरक प्रश्नानाम् उत्तरं यच्छन् सः अवदत् यत् वन्दे भारत एक्सप्रेस याने विशेषतः एंटी क्लाइम्बिंग इत्यस्य तन्त्रस्य प्रयोगः कृतः। एतस्य तन्त्रस्य मुख्यम् उद्देश्यं दुर्घटनायाः समये रेल कक्षः परस्परम् उपरि आरोहणं रोद्धुं तथा च यात्रिणां जीवनं रक्षितुम् अस्ति। मन्त्रिणां बलपूर्वकम् उक्तं यत् सर्वकारः रेल यात्रां सुरक्षिततरां कर्तुं कटिबद्धो वर्तते। ह्यः प्रातः गुजरात राज्यस्य मुन्द्रा पोताश्रये जगलाडकी इति नामकः विशालः भारतीयपोतः खनिजतैलस्य महत् परिमाणं नीत्वा प्राप्तवान्। एषः पोतः संयुक्त अरब अमीरात देशात् प्रायः 8000 मेट्रिक टन परिमितम् उच्च गुणवत्तायुक्त खनिजतैलम् आनयति। अस्मात् पूर्वं शिवालिक इति पोतः मुन्द्रा नगरे तथा नन्दादेवी इति पोतः वाडिनार पोताश्रये अपि प्राप्तवन्तौ। पोता अधिकारिणः तैल निक्षेपणस्य कार्यं सुचारुरूपेण प्रचालयन्ति, येन देशस्य परिष्करणशालासु तैल वितरणं शीघ्रं भवेत्। इस्राएल देशस्य रक्षा मंत्री इस्राएल काट्ज अद्य
ह्यः सबलं प्रतिपादितवान् यत् इस्रायेली सैन्येन ईरान देशस्य धीमान् मन्त्री इस्माइल खतीबः हतः। भारतीय ऋतुविज्ञान विभागेन छत्तीसगढ़, हिमाचल प्रदेश, विदर्भ क्षेत्रेषु विद्युत् गर्जन समेत्य झञ्झावातो भविष्यति इति आशंकाम् अभिलक्ष्य ऑरेंज अलर्ट इति सञ्चेतना प्रख्यापिता। विभागस्य अनुसारम् उत्तराखण्ड, मध्यप्रदेश, गुजरात, महाराष्ट्र, कर्णाटक राज्येषु अपि विद्युदीय मेघगर्जनं तीव्र वेगयुक्तः वायुः च प्रचलति इति संभावना वर्तते। फ्रांस देशस्य पालेस डे स्पोर्ट्स क्रीडाङ्गणे ओलिन्स मास्टर्स बैडमिंटन प्रतिस्पर्धायां पुरुष एकल वर्गे आयुष शेट्टी किरण जार्ज इत्येन पराजित्य षोडशे चक्रे प्रविष्टवान्। राष्ट्रपति द्रौपदी मुर्मू, उपराष्ट्रपति सीपी राधाकृष्णन वर्यः, प्रधानमन्त्री नरेन्द्र महोदयः च अन्याः ज्येष्ठ नेतारः सर्वेभ्यः देशवासिभ्यः युगादि पर्वणः शुभाशयान् प्रोक्तवन्तः इति वार्ताः। धन्यवादाः।